13வது தசகம் हिरण्याक्षवधम् सान्त्रानन्दारागम् हिरण्याक्षं तावत् वरदभवदन्वेषणपरं सरन्तं सांवर्ते भयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुतीर्नारदमुनिः शनैरुचे नन्दन् तनुजमपि निन्दस्तव बलम् समायावी विष्णुर्हरति भवतीयां वसुमतीं प्रभो कष्टं कष्टं किमितमिति तेनाभिगतितः न तत्क्वासौ क्वासाविति स मुनिना दर्शितपथो भवन्तं सम्प्राप्त तरुणिधरमुद्यन्तमुदगात् अहो अरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तं दिदिसुतम् अवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि सकितां स्वेन महसा भयोवादावादाय रसपमुदयुक्ता मृदमिदौ गदाबाणौ दैत्येतोऽपि गृहिणोन्नतगतो नियुक्तेन क्रीडन् कटकटरवोत् पुष्टवियता रणालोकौ सुख्यात् मिलति सुरसङ्गे धृतममुं निरुन्ध्या सन्ध्याता प्रथममिति दाद्रा जगदीशे गदोन्मत्ते तस्मिन् तव खलु गतायां तिथिभुवो गदागादात् भूमौ झटिति पतितायां महभो मृदुस्मेरास्य सत्त्वं तनुजकुलनिर्मूलचमचनम् महाचक्रं स्मृत्वा करभुवि तदा नोरुष्ये ततः शूलं कालप्रतिमऋषि दैत्ये विसृजति त्वयि चिन्तन्त्येन करकलितचक्रप्रकरणात् समारुष्टो मुष्ट्या सकलविदं समदनो कलन्माये माया त्वयि किल जगन्मोहनहरी भवच्चक्रद्योतिष्कणलवनिपातेन विदुते ततो मायाचक्रे विततकनरोषान्तमनसां करिष्ठाभिः मुष्टिः प्रकृतिभिः अभिघ्नन्तम् असुरं कराग्रेण स्वेन श्रवणपथमूले निरवतिः महाकायः सोऽयं तव करसरोजप्रमथितो कलद्रक्तो वक्त्र अपतत् ऋषिभिः श्लाघितयतिः तथा त्वम् उत्तमप्रमथपर विद्योतिहृदया मुनीन्द्रा सान्त्राभिः स्तुतिभिः अनुवन् अध्वरतनुं त्वचिच्छन्दो रोमस्वपि कुशगणचक्षुषीकृतं चतुर्होताराङ्ग्रौ सुखमपि वदने चोत्तरयितां दृढा जिह्वायां बोधे परपुरुषकर्णे च समसा विभो सोमो वीर्यं वरदकलदेशे युगवसतः मुनीन्द्रैः इत्यादि स्तवनमुखरैः मोदितमनाः महीयस्यास्य मूर्ध्या विमलतरकीर्त्या च विलसन् स्वदीक्षण्यं सम्प्राप्त सुकरसविहारी मधुरिभो निरुन्ध्यारोगं मे सकलमपि वादालय पते सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।